सर्वेभ्यो नमः। स्वागतम्। वंशी विभूषितकरान् नवनीरदाभात् पीताम्बरादरुणबिम्बफलाधरोष्टात् पूर्णेन्दुसुन्दरमुखात् अरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने। अहो भाग्यं नन्दगोपौरजौकसाम् यन्मित्रं परमानन्दं पूर्णं ब्रह्म सनातनम् वन्दे नन्दौरजस्त्रीणां पादरेणुम् अभीक्ष्णशः यासां हरिकथोद्गीतं पुनाति भुवनत्रयम् यं प्रव्रजन्तमनुपेतमपेतकृत्यम् द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। श्रूयतां देवदेवेश नारायण जगत्पते त्वदीयेनावधानेन कथयिष्ये शुभाः कथाः। अनंत कल्याण गुणगण सिंधोः कर्तुमकर्तुम् अन्यथा कर्तुं समर्थस्य सर्वतंत्र स्वतंत्रस्य सर्वज्ञ सर्वज्ञस्य सर्वव्यापकस्य सर्वशक्तिमतः सच्चिदानन्दस्य परब्रह्मणः श्रीकृष्णस्य मधुरातिमधुरां ललितातिललितां अतिमनोहरां लीलागाथां वयं पठन्तः स्मः। ताश्च लीलाः परमभागवतस्य परीक्षिन्निमित्तेन योगीन्द्रः शुकः गंगातटे देवर्षिमुनिजनानां समूहे गायति बोधयति। ताश्च लीलाः 90 संख्याकैः अध्यायैः श्रीमद्भागवत महापुराणस्य दशमस्कन्धे प्रसिद्धाः। तासां संक्षेपरूपं कवीश्वरस्य नारायणभट्टतिरेः कविताभिः वयं पश्यन्तः स्मः। गत पठने बलरामसहितस्य बालकृष्णस्य बाल्यकालीनाः लीलाः वयं पठितवन्तः श्रुतवन्तः। तत्र अघासुरसंहारस्य निमित्तेन
सृष्टिकर्तुः प्रजापतेः गर्वापहरणाय कश्चन संकल्पः भगवान् मनसि कृत्वा लीलाम् अकरोत्। यस्यां लीलायाम् अघासुरस्य वधः, ब्रह्मणः गर्वपरिहारः, एषा अतिविचित्रा अतिविलक्षणा दिव्यातिदिव्या मधुरातिमधुरा लीला भागवतानाम् अतिप्रिया सा लीला। या भगवल्लीला एकवर्षपर्यन्तं समानतया आसीत्, प्रचलति। बाल्ये वयसि प्रारब्धा सा लीला पौगण्डे वयसि पूर्णा जाता। तत्र वनभोजनं निमित्तीकृत्य सर्वान् बाल बालान् एकीकृत्य विविधाः पदार्थाः पूर्वदिने एव सम्पादयित्वा संगृह्य अतिसुमधुरवेषान् धृत्वा सर्वे बालाः अत्यन्तम् उत्साहेन प्रातरेव गोवत्सैः सह गोभिः सह मित्रैः सह वनं प्रस्थिताः। मध्ये मार्गे महाजगररूपेण भगवन्नाशार्थं कंसेन प्रेषितः अघासुरः मार्गम् अवरुद्ध्य गुहा यथा दृश्यते तथा मुखम् उद्घाट्य बालान् आकर्षितवान्। बालाः तस्य मुखे प्रविष्टाः, तदनन्तरं गावः प्रविष्टाः, तदनन्तरं गोवत्साः प्रविष्टाः। बालकृष्णः सर्वं जानाति। अग्रजेन सह हसन् अघासुरः किं चिन्तयति इति कौतुकेन पश्यन् आस्ते। सर्वेषां प्रवेशात् परमपि सः अघासुरः मुखं न बध्नाति, न पिदधाति। सः प्रतीक्षन् अस्ति कदा कृष्णः प्रविशेत्। अन्ततो गत्वा अग्रजेन सह कृष्णः अपि तस्य मुखे प्रविशति। प्रवेशानन्तरं झटिति सः अघासुरः मुखं पिदधाति, येन तस्य मुखतः उदरपर्यन्ते बृहत् मार्गे गोपवत्साः, गोवत्साः, गावः सर्वेपि मृतप्रायाः अभवन्। घनान्धकारः, तस्य उदरगतः वैश्वानरः, तस्य तापः, तत्र च वायोः अभावः, तेन सर्वेपि गतप्राणा इव अभवन्। ते सर्वे कृष्णं स्मरन्ति, हे कृष्ण हे कृष्ण हे कृष्ण रक्ष मां पाहि मां, रक्ष मां पाहि मां। तदानीं कृष्णः
स्वशरीरं शनैः शनैः वर्धयते। यथा यथा कृष्णस्य शरीरं वर्धते तथा तथा सः अघासुरः पीडाम् अनुभवति। अन्ततो गत्वा सः कृष्णं बहिः क्षेप्तुम् असमर्थः, अन्तः निगलितुम् असमर्थः सन् कृष्णस्य शरीरवृद्धिकारणेन द्वेधा भग्नो जातः। एवम् अघासुरः मृतः। तदनन्तरं तत्र यावन्तः बालाः, गावः, वत्साः तान् सर्वान् परमकारुणिकया अमृतदृष्ट्या सञ्जीवयति श्रीकृष्णः। ते सर्वेपि चकितचकिताः, विस्मिताः स्वमित्रस्य कृष्णस्य अत्यद्भुतं पराक्रमं, सामर्थ्यं, बलं सर्वम् अनुभूय अत्यन्तम् उत्साहेन कृष्णनाम संकीर्तनं प्रारब्धवन्तः। सर्वे कृष्णनाम संकीर्तनं कुर्वन्ति। कृष्णः गोभिः सह, गोवत्सैः सह शनैः शनैः वृन्दावनतः दूरं वनभोजनार्थं गच्छति। अग्रे गत्वा मध्याह्नसमये यदा भोजनार्थं सर्वे उपविष्टाः, एकत्र गावः, एकत्र गोवत्साः नवकोमलतृणानि भक्षयित्वा यमुना मधुरजलं पीत्वा रोमन्थचरन्तः, रोमन्थं कुर्वन्तः सुखेन कदम्बवने उपविष्टाः। अन्यस्मिन् वने एते सर्वे बालाः उपविष्टाः पङ्क्तिशः। तत्र मण्डलं कारितवान् कृष्णः। पत्रावल्यः तत्र सर्वेषां पुरतः स्थापिताः। सर्वे स्वस्य गृहात् आनीतान् पदार्थान् सर्वेभ्यः परिवेशयन्ति। एवं प्रकारेण अत्यन्तम् उत्तमं वनभोजनम् आरब्धम्। तदा सृष्टिकर्ता ब्रह्मा एषः कः बालः यः एवं किमपि किमपि आचरति, सर्वे जनाः मां विस्मृत्य, अन्यान् देवान् विस्मृत्य, स्वस्व धर्मकार्याणि विस्मृत्य केवलम् अस्यैव गुणगानं कुर्वन्ति, अस्यैव सेवनं कुर्वन्ति, अस्यैव अनुसरणं कुर्वन्ति। कश्चन लम्पटः, कश्चन धूर्तः, शठः, चोरः एषः। इदानीम् अहं पश्यामि एषः किं कुर्यात् इति ब्रह्मणः मनसि आगतं। सः गोवत्सान्, गाश्च अपहृत्य स्वलोकं नीतवान्। यदा गोपवत्सैः, गोबालैः ज्ञातं, कृष्णमित्रैः ज्ञातं गावः न दृश्यन्ते, गोवत्साः न दृश्यन्ते, ओहो एषा पितामहस्य लीला, अस्तु चिन्ता मास्तु, अहं सर्वं समीकरोमि इति कृत्वा कृष्णः किं वदति, अस्तु अहं कुत्र सन्ति ते पश्यामि, भवन्तः अत्रैव तिष्ठन्तु, चिन्ता मा करोतु, अहम् आगमिष्यामि इति वदति। कृष्णः किञ्चित् दूरं गच्छति। तावता ब्रह्मा आगत्य सर्वान् बालान् अपि गृह्णाति, स्वमायया ब्रह्मलोकं नयति। इदानीं कृष्णः एकः एव अवशिष्टः। सर्वे ब्रह्मणा स्वलोके
निर्बन्धने स्थापिताः। इदानीं कृष्णः चिन्तयति, ओहो मत्पुत्रः सः, अहमेव तस्मै पदं दत्तवान्, मत्प्रेरणया एव सः सर्वं करोति, सामर्थ्यमपि मत्तः एव सः प्राप्तवान्, किञ्च इदानीं मामेव अवमन्यते, अस्तु अस्य चिकित्सा कर्तव्या। एवं विचिन्त्य अतिविलक्षणा लीला श्रीकृष्णः अकरोत्। सा का इत्युक्तौ अतिसुन्दरं वर्णनं करोति तत्र शुकाचार्यः भागवते। यावद्वत्सकवत्सपाल्पकवपुः यावत्कराङ्घ्र्यादिकम् इत्यादि श्लोकैः। नाम सर्वे बालाः, सर्वाः गावः, सर्वे गोवत्साः स्वयं श्रीकृष्णः अभवत्, सर्वस्वरूपः अभवत्। न केवलं तेन बालानां रूपं धृतम्, अपि तु बालानां वस्त्राणि, तेषां साधनानि, तेषां हस्ते विद्यमान वस्तूनि, तेषां स्वभावः, तेषां गुणाः, तेषां बलरूप शरीर सामर्थ्यादिकं सर्वं स्वयमेव अभवत्। तथैव गावः, तथैव गोवत्साः, सर्वमपि कृष्णरूपम्। शनैः सायंकाले वृन्दावने प्रविष्टाः। सर्वे आश्चर्यम् अनुभवन्ति, अद्य मम पुत्रः अधिकं शोभते, आकर्षकः भाति। अन्या गोपिका वदति, अद्य मम गौः अधिकं दुग्धं प्रयच्छति। अपरा गोपिका वदति, अद्य अस्माकं गृहे कलहः एव नास्ति, सर्वे अत्यन्तम् आनन्देन वसन्ति। एवं प्रकारेण नन्दगोकुले सर्वत्र सर्वगृहेषु केवलम् आनन्दोत्सवः एव। यतोहि तेषां गोष्ठे विद्यमानाः गावः, गवां वत्साः, एते सर्वे श्रीकृष्णाः एव। तेषां ये पुत्राः, पौत्राः, भ्रातरः, मित्राणि, ते सर्वेपि श्रीकृष्णाः एव। एवं भगवतः अत्यन्तं मधुरातिमधुरा लीला। कोऽपि न ज्ञातवान् कथम् इदं परिवर्तनं जातम्। प्रतिनित्यं गोकुले नूतनाः उत्सवाः, कुत्रापि कलहः नास्ति, कुत्रापि भयं नास्ति, केषामपि अपघातादिकं नास्ति, रोगादिकं नास्ति। सर्वेषां सौख्यमपि प्रवृद्धं, सर्वेषां धर्मबुद्धिः प्रवृद्धा, सर्वे बालाः अपि अत्यन्तं विनयेन मातुः पितुः ज्येष्ठानाम् आज्ञापालनं सेवनं कुर्वन्ति। न जाने किं जातं, किंच गोकुलं वैकुण्ठापेक्षया अपि अधिकं विशिष्टं जातम्। अत्र इदं सर्वं चलति। तत्र ब्रह्मा चिन्तयति, ओहो सः कृष्णः इदानीं किं करोति, किं कुर्वन् अस्ति, अहं पश्यामि। सः आगत्य पश्यति,
सः आश्चर्यचकितो जातः। अरे बालाः सन्ति, गावः सन्ति, वत्साः सन्ति, सर्वं यथा पूर्वमस्ति, मया अपहृतं तत् कुत्र गतं, तत् केन पुनः अत्र प्रेषितम् इति भ्रान्त्या पुनः सः स्वलोकं गत्वा पश्यति। तत्र सर्वे सन्त्येव बन्धने, कारागारे। तर्हि एते के ते के, एवम् अत्यन्तं भ्रान्तः। तत्र कथारूपेण बहु विचित्राः कथाः वयं शृणुमः। अस्तु, एवं सा लीला वर्षपर्यन्तम् आसीत्। पुनः ब्रह्मा आगत्य भगवतः महिमानं सम्यक् अवगम्य भगवन्तं साष्टाङ्गदण्डवत् प्रणामं कृत्वा शरणमुपगच्छति। तदा भगवान् स्वलीलोपसंहरणं करोति। ब्रह्मा च स्वकारागारे स्थापितान् सर्वान् अत्र पुनः प्रापयति। तस्मिन् सन्दर्भे ब्रह्मा कृष्णस्य स्तुतिं करोति। या स्तुतिः श्रीमद्भागवते अत्यन्तं प्रसिद्धा। नौमीड्यते भ्रवपुषे तडिदम्बराय इत्यादि श्लोकैः तस्यां स्तुतौ ब्रह्मा एवं वदति, अहो भाग्यम नंदगोपव्रजौकसां यन्मित्रं परमानंदम पूर्णं ब्रह्म सनातनम। नंदस्य गोकुले ये व्रजजनाः सन्ति तेषाम् अहो भाग्यम। मनुष्यत्वेन भाग्यशालिनः सर्वे सन्ति, किंच भारते जन्म प्राप्य तत्रापि पुनः यमुनातीरे मधुरा प्रान्ते जन्म प्राप्य अधिकं भाग्यम। तत्रापि पुनः भगवत् सान्निध्यम् इति कृत्वा अहो भाग्यम्। ततश्च पुनः सः भगवान् स्वयं सर्वरूपः सन् वर्षपर्यन्तम् एतैः सह लीलां करोति, सर्वान् आनन्दयति। ईदृशं भाग्यं तु स्वर्गे अपि नास्ति, वैकुण्ठे अपि नास्ति, ऋषीणाम् आश्रमेषु नास्ति, तपस्विनां गुहासु नास्ति, कुत्रापि नास्ति। केवलं वृन्दावने एव, केवलम् अत्रैव। अनेके अवताराः आसन्, अनेकेषु क्षेत्रेषु अनेकाः लीलाः भगवतः सन्ति, किञ्च ईदृशी लीला एतावत्पर्यन्तं मम जीवने अहं कदापि न दृष्टवान्, न श्रुतवान्, नैव च अनुभूतवान्। अतः अहोभाग्यम् इत्यस्य द्विरुक्तिं करोति। अहोभाग्यम्, अहोभाग्यम्। एतावत् भाग्यं तु प्रह्लाद नारद पराशर पुण्डरीकादीनामपि नास्ति। एतावत् भाग्यं तु विश्वामित्र वामदेव कश्यपादि ऋषीणां नास्ति। एतावत् भाग्यं तु इंद्राग्नि यम निरृति इत्यादि देवतानामपि नास्ति। एतावत् भाग्यं तु शनक सनंदनादीनां जय विजयादीनां वैकुंठवासिनामपि नास्ति। किं पुण्यमेतेषां, किं भाग्यमेतेषां यत् पूर्णं सनातनं ब्रह्म एतैः सह मित्रं भूत्वा खेलति, क्रीडति, एतैः सह संचरति, एतेषां गृहे वसति, एतैः सह भाषणम् आलापनं सर्वं करोति। अतः अहो भाग्यम नंदगोपो व्रजौकसाम्। अन्ततो गत्वा बहु विषयाः सन्ति तत्र। तस्याः लीलायाः पठनम् अस्माभिः गतदिवसे समापितं। ततः अग्रे अन्याः बह्व्यः लीलाः याः पौगण्डे वयसि श्रीकृष्णः अकरोत्
ताः लीलाः अद्य कांश्चन लीलाः पश्यामः पुनः अग्रे तस्य अनुवर्तनं करिष्यामः। आगच्छन्तु इदानीं वयं अद्य किं दशकम् अस्ति 53तमं दशकं ततः आरम्भं कुर्मः। आगच्छन्तु क्रमशः एकैकं श्लोकं वयं पठामः। अतीत्य बाल्यं जगतां पते त्वम् अतीत्य बाल्यं जगतां पते त्वम् अतीत्य बाल्यं जगतां पते त्वम् उपेत्य पौगण्डवयो मनोज्ञम् उपेत्य पौगण्डवयो मनोज्ञम् उपेत्य पौगण्डवयो मनोज्ञम् उपेक्ष्य वत्सा वनमुत्सवेन उपेक्ष्य वत्सावनमुत्स्यवेन उपेक्ष्य वत्सावनमुत्स्यवेन प्रावर्तथा गोगणपालनाय प्रावर्तथा गोगणपालनायाम् प्रावर्तथा गोगणपालनायाम्। उत्तमम् उत्तमम्। उपक्रमस्यानुगुणैव सेयम् उपक्रमस्यानुगुणैव सेयम् उपक्रमस्यानुगुणैव सेयम् मरुत्पुराधीश तव प्रवृत्तिः मरुत्पुराधीश मरुत्पुराधीश तव प्रवृत्तिः मरुत्पुराधीश तव प्रवृत्तिः गोत्रा परित्राणकृतेऽवतीर्णः गोत्रापरित्राणकृतेऽवतीर्णः गोत्रापरित्राणकृतेऽवतीर्णः तदेव देवारभथास्तदायत् तदेव देवारभतास्तदायत् तदेव देवारभतास्तदायत्। उत्तमम्। कदापि रामेण समं वनान्ते कदापि रामेण समं वनान्ते कदापि रामेण समं वनान्ते वनश्रियं वीक्ष्य चरन् सुखेन वनश्रियं वीक्ष्य चरन् सुखेन वनश्रियं वीक्ष्य चरन् सुखेन श्रीदामनाम्नः स्वसखस्य वाचा श्रीदामनाम्नः स्वसख्यस्य वाचा श्रीदामनाम्नः स्वसखस्य वाचा मोदादगाधेनुककाननं त्वम् मोदादगाधेनुककाननं त्वं मोदादगाधेनुककाननं त्वम्। उत्तमम्। उत्तालताली निवहेत्वदुक्त्या उत्तालताली निवहेत्वदुक्त्या उत्तालताली निवहेत्वदुक्त्या बलेन धूतेऽथ बलेन दोर्भ्याम् बलेन धूतेऽथ बलेन दोर्भ्याम् बलेन धूतेऽथ बलेन दोर्भ्याम् मृदुः खरश्चाभ्यपतत्पुरस्तात् मृदुः खरश्चाभ्यपतत् पुरस्तात् मृदुः करश्चाभ्यपतत् पुरस्तात् फलोत्करोधेनुकदानवोऽपि फलोत्करो धेनुकदानवोऽपि फलोत्करो धेनुकदानवोऽपि। उत्तमम्। समुद्यतो धैनुकपालनेऽहम् समुद्यतो दैनुकपालनेऽहं समुद्यतो दैनुकपालनेऽहं
वधं कथं धैनुकमद्य कुर्वे అతం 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 వదం అని ఉంది, అది రివర్స్ ఆ గురుజీ. అతం వదం చెప్పండి. కథం వదం దైనుకమద్య కుర్వే, కథం వదం దైనుకమద్య కుర్వే. ఇతీవ మత్వా ధ్రువమగ్రజేన ఇతీవ మత్వా ధ్రువమగ్రజేన, ఇతీవ మత్వా ధ్రువమగ్రజేన. సురౌఘరోద్ధారమజీఘతస్త్వం సురౌగయోద్ధారమజీగణస్త్వం, సురౌగయోద్ధారమజీగణస్త్వం. ఉత్తమం. తదీయభృత్యానపి జంబుకత్వేన तदीयभृत्यानपि जम्बुकत्वेन, तदीयभृत्यानपि जम्बुकत्वेन ఉపాగతానగ్రజసంయుతస్త్వం उपागतानग्रजसंयुतस्त्वम्, उपागतानग्रजसंयुतस्त्वम्. జంబూఫలానేవ తదా నిరాస్తః जम्बूफलानीव तदा निरास्थः, जम्बूफलानीव तदा निरास्थः. తాళేషు ఖేలన్ భగవన్ నిరాస్తః तालेषु खेलन् भगवन्निरास्थः, तालेषु खेलन् भगवन्निरास्थः. ఉత్తమం. దశకం. 53 దశకం. వినిఘ్నతి త్వయ్యథ జంబుకౌఘం विनिघ्नति त्वय्यथ जम्बुकौघम्, विनिघ्नति त्वय्यथ जम्बुकौघम्. సనామకత్వాద్వరుణస్తదానీం सनामकत्वाद्वरुणस्तदानीं, सनामकत्वाद्वरुणस्तदानीं. భయాకులో జంబుకనామధేయం भयाकुलो जम्बुकनामधेयम्, भयाकुलो जम्बुकनामधेयम्. శృతి ప్రసిద్ధం వ్యధితేతి మన్యే श्रुतिप्रसिद्धं व्यधितेति मन्ये, श्रुतिप्रसिद्धं व्यधितेति मन्ये. ఉత్తమం. తవావతారస్య ఫలం మురారే తవావతారస్య ఫలం మురారే, తవావతారస్య ఫలం మురారే. సంజాతమద్యేతి సురైర్నుతస్త్వం సంజాతమద్యేతి సురైర్నుతస్త్వం, సంజాతమద్యేతి సురైర్నుతస్త్వం. సత్యం ఫలం జాతమిహేతిహాసీ సత్యం ఫలం జాతమిహేతిహాసీ, సత్యం ఫలం జాతమిహేతిహాసీ. బాలः సమం తాళఫలాన్యభుంక్తాః బాలः సమం తాళఫలాన్యభుంక్తాః, బాలः సమం తాళఫలాన్యభుంక్తాః. ఉత్తమం. మధుద్రవసృంతి బృహంతి తాని మధుద్రవసృంతి బృహంతి తాని, మధుద్రవసృంతి బృహంతి తాని. ఫలాని మేదో భరభృంతి భుక్త్వా ఫలాని మేదో భరభృంతి భుక్త్వా, ఫలాని మేదో భరభృంతి భుక్త్వా. తృప్తైశ్చ దృప్తైర్భవనం ఫలౌఘం తృప్తైశ్చ దృప్తైర్భవనం ఫలౌఘం, తృప్తైశ్చ దృప్తైర్భవనం ఫలౌఘం. వహద్భిరాగాః ఖలు బాలకైస్త్వం వహద్భిరాగాః ఖలు బాలకైస్త్వం, వహద్భిరాగాః ఖలు బాలకైస్త్వం. ఉత్తమం. హతో హతో ధేనుక ఇత్యుపేత్య हतो हतो धेनुक इत्युपेत्य, हतो हतो धेनुक इत्युपेत्य. ఫలాన్యదద్భిర్మధురాణి లోకైః फलान्यदद्भिर्मधुराणि लोकैः, फलान्यदद्भिर्मधुराणि लोकैः.
जयेति जीवेति नुतो विभो त्वम् जयेति जीवेति नुतो विभो त्वम् जयेति जीवेति नुतो विभो त्वम् मरुत्पुराधीश्वर पाहि रोगात् मरुत्पुराधीश्वर पाहि रोगात् मरुत्पुराधीश्वर पाहि रोगात् धेनुकासुरवधवर्णनं 53 दशकम् वृंदावन विहारी कृष्ण की जय। जय हो। इदानीं कालीयमर्दनलीलायाः प्रारम्भः। त्वत्सेवोत्कः सौभरिर्नाम पूर्वम् त्वत्सेवोत्कः सौभरिर्नाम पूर्वम् त्वत्सेवोत्कः सौभरिर्नाम पूर्वम् कालिन्द्यन्तरद्वादशाब्दं तपस्यन् कालिन्द्यन्तर्द्वादशाब्दं तपस्यन् मीनव्राते स्नेहवान् भोगलोले मीनव्राते स्नेहवान् भोगलोले तार्क्ष्यं साक्षादैक्षताग्रे कदाचित् तार्क्ष्यं साक्षात् एकक्षताग्रे कदाचित् तार्क्ष्यं साक्षात् एकक्षताग्रे कदाचित् उत्तमम्। ऐक्षताग्रे कदाचित् ऐक्षताग्रे कदाचित् वाहन्तं सक्षुधं त्रिक्षसूनुम् त्वद्वाहन्तं सक्षुधं तृक्षसूनुम् त्वद्वाहन्तं सक्षुधं तृक्षसूनुम् मीनं कञ्चिज्जक्षतं लक्षयन् सः मीनं कञ्चिज्जक्षतं लक्षयन् सः मीनं कञ्चिज्जक्षतं लक्षयन् सः तप्तश्चित्ते शप्तवानत्र चेत्त्वम् तप्तश्चित्ते शप्तवानत्र चेत्त्वम् तप्तश्चित्ते शप्तवानत्र चेत्त्वम् जन्तून् भोक्ता जीवितं चापि मोक्ता जन्तून् भोक्ता जीवितं चापि मोक्ता जन्तून् भोक्ता जीवितं चापि मोक्ता उत्तमम् उत्तमम्। तस्मिन् काले कालियः क्ष्वेलदर्पात् तस्मिन् काले कालियः क्ष्वेलदर्पात् तस्मिन् काले कालियः क्ष्वेलदर्पात् सर्पारातेः कल्पितं भागमश्नन् सर्पाराते कल्पितं भागमश्नन् सर्पाराते कल्पितं भागमश्नन् तेन क्रोधात् त्वत्पदां भोजभाजा तेन क्रोधात् तत्पदां भोजभाजा तेन क्रोधात् तत्पदां भोजभाजा पक्षक्षिप्तस्तद्दुरापं पयोगात् तद्दुरापं पयोगात् पक्षक्षिप्तस्तद्दुरापं पयोगात् उत्तमम् उत्तमम्। घोरे तस्मिन् सूरजानीरवासे घोरे तस्मिन् सूरजानीरवासे घोरे तस्मिन् सूरजानीरवासे तीरे वृक्षा विक्षताः क्ष्वेलवेगात् तीरे वृक्षा विक्षताः क्ष्वेलवेगात् तीरे वृक्षा विक्षताः क्ष्वेलवेगात्
पक्षिविव्राताः पेतुरभ्रे पतन्तः पक्षिर्व्राता पेतुरभ्रे पतन्तः पक्षिर्व्राता पेतुरभ्रे पतन्तः कारुण्यार्द्रं त्वन्मनस्तेन जातम् कारुण्यार्द्रं त्वन्मनस्तेन जातं कारुण्यार्द्रं त्वन्मनस्तेन जातम् उत्तमम् उत्तमम् काले तस्मिन्नेकदासीरपाणिम् काले तस्मिन्नेकदासीरपाणिम् काले तस्मिन्नेकदासीरपाणिम् मुक्त्वा याते यामुनं काननान्दम् मुक्त्वा याते यामुनं काननान्तम् मुक्त्वा याते यामुनं काननान्तम् त्वय्युद्दामग्रीष्मभीष्मोष्मतप्ता त्वय्युद्दामग्रीष्मभीष्मोष्मतप्ता त्वय्युद्दामग्रीष्मभीष्मोष्मतप्ताः गोपाला व्यापिबन् क्ष्वेलतोऽयम् गोपाला व्यापिबन् क्ष्वेलतोऽयम् गोपाला व्यापिबन् क्ष्वेलतोऽयम् उत्तमम् नश्यज्जीवान् विच्युतान् क्ष्मातलेतान् नश्यज्जीवान् विच्युतान् क्ष्मातलेतान् नश्यज्जीवान् विच्युतान् क्ष्मातलेतान् विश्वान् पश्यन्नच्युत त्वं दयार्द्रः विश्वान् पश्यन् अच्युत त्वं दयार्द्रः विश्वान् पश्यन्यच्युत त्वं दयार्द्रः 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 प्राप्योपान्तं जीवयामासि तद्राक् प्राप्योपान्तं जीवयामासि तद्राक् प्राप्योपान्तं जीवयामासि तद्राक् पीयूषाम्भो वर्षिभिः श्रीकटाक्षैः पीयूषाम्भो वर्षिभिः श्रीकटाक्षैः पीयूषाम्भो वर्षिभिः श्रीकटाक्षैः उत्तमम् उत्तमम् किं किं जातो हर्षवर्षातिरेकः किं जातो हर्षवर्षातिरेकः किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्युत्थिता गोपसङ्घाः सर्वाङ्गेषु इत्युत्थिता गोपसङ्घाः सर्वाङ्गेषु इत्युत्थिता गोपसङ्घाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः तद्विदन्तः दृष्ट्वाग्रे त्वां तत्कृतं तद्विदन्तः त्वत्कृतं तद्विदन्तः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः दृष्टनाना प्रभावाः त्वामालिङ्गन् दृष्टनाना प्रभावाः त्वामालिङ्गन् दृष्टनाना प्रभावाः गावश्चैवं लब्धजीवाः क्षणेन गावश्चैवं लब्धजीवाः क्षणेन गावश्चैवं लब्धजीवाः क्षणेन
पीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् स्फीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् स्फीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् द्रागावौरुः सर्वतो हर्षबाष्पम् द्रागाववृः सर्वतो हर्षबाष्पम् द्रागाववृः सर्वतो हर्षबाष्पम् व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः व्यामुञ्च्यन्तो मन्दमुद्यन्निनादाः व्यामुञ्च्यन्तो मन्दमुद्यन्निनादाः उत्तमम् रोमाञ्चोऽयं सर्वतो नः शरीरे रोमाञ्चोऽयं सर्वतो नः शरीरे रोमाञ्चोऽयं सर्वतो नः शरीरे भूयस्यन्तः काचिदानन्दमूर्च्छा भूयस्यन्तः काचिदानन्दमूर्च्छा भूयस्यन्तः काचिदानन्दमूर्च्छा आश्चर्योऽयं क्वेलवेगो मुकुन्देति आश्चर्योऽयं क्ष्वेलवेगो मुकुन्देति आश्चर्योऽयं क्ष्वेलवेगो मुकुन्देति उक्तो गोपैर्नन्दितो वन्दितो भूः उक्तो गोपैर्नन्दितो वन्दितो भूः उक्तो गोपैर्नन्दितो वन्दितो भूः उत्तमम् एवं भक्तान्मुक्तजीवानपि त्वम् एवं भक्तान्मुक्तजीवानपि त्वम् एवं भक्तान्मुक्तजीवानपि त्वम् मुग्धापाङ्गैरस्तरोगांस्तनोषि मुग्धापाङ्गैरस्तरोगांस्तनूषि मुग्धापाङ्गैरस्तरोगांस्तनूषि तादृग्भूतस्फीतकारुण्यभूमा ताद्गृह्भूतस्फीतकारुण्यभूमा ताद्गृह्भूतस्फीतकारुण्यभूमा रोगात्पाया वायुगेहाधिवास रोगात्पाया वायुगेहाधिवास रोगात्पाया वायुगेहाधिवास उत्तमम् इति कालीयमर्दने विषजलेन मृतानां गोपानाम् उज्जीवनवर्णनम् चतुष्पञ्चाशन् दशकम् कालीयमर्दन श्रीकृष्ण की जय। अथ वारिणि घोरतरं फणिनम् अथ वारिणि घोरतरं फणिनम् अथ वारिणि घोरतरं फणिनम् विदिताखिलशास्त्रसुधा जलधे तदेव वृत्तं नाम त्रोटकवृत्तं प्रतिवारयितुं कृतधीर्भगवन् प्रतिवारयितुं कृतधीर्भगवन् प्रतिवारयितुं कृतधीर्भगवन् द्रुतमारिथतीरगनीपतरुं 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 विषमारुतशोषितपर्णचयम् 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 उत्तमम् अधिरुह्य पदाम्बुरुहेण च तम् अधिरुह्य पदाम्बुरुहेण च तम् अधिरुह्य पदाम्बुरुहेण च तम्
नवपल्लवतुल्यमनोज्ञरुचा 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 हृदवारिणि दूरतरन्यपतः ह्रदवारिणि दूरतरं न्यपतः ह्रदवारिणि दूरतरन्यपतः परिघूर्णितघोरतरङ्गगणे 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 उत्तमम् भुवनत्रयभारभृतो भवतः भुवनत्रयभारभृतो भवतः भुवनत्रयभारभृतो भवतः गुरुभारविकम्पि विजृम्भिजला गुरुभारविकम्पि विजृम्भिजला गुरुभारविकम्पि विजृम्भजला परिमज्जयति स्म धनुःशतकम् परिमज्जयति स्म धनुःशतकम् परिमज्जयति स्म धनुःशतकम् तटिनी झटिति स्फुटघोषवती तटिनी झटिति स्फुटघोषवती तटिनी झटिति स्फुटघोषवती उत्तमम् अथ दिक्षु विदिक्षु परिक्षुभित अथ दिक्षु विदिक्षु परिक्षुभित अथ दिक्षु विदिक्षु परिक्षुभित भ्रमितोदरवारिनिनादभरैः पूर्णिमा हाँ हाँ भ्रमितोदरवारिनिनादभरैः भ्रमितोदरवारिनिनादभरैः उदकादुदगादुरगाधिपतिः उदकादुदगादुरगाधिपतिः उदकादुदकादुरगाधिपतिः त्वदुपान्तमशान्तरुषान्धमनाः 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 उत्तमम् फणशृङ्गसहस्रविनिसृमर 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 ज्वलदग्निकणोग्रविषाम्बुधरम् ज्वलदग्निकनोग्रविशाम्बुधरम् विशाम्बुधरम् पुरतः फणिनं समलोकयथाः पुरतः फणिनं समलोकयथा पुरतः फणिनं समलोकयथा भूशृङ्गिणमञ्जनशैलमिव मञ्जनशैलमिव बहुशृङ्गिनमञ्जनशैलमिव उत्तमम् ज्वलदक्षिपरीक्षरदुग्रविष ज्वलदक्षिपरीक्षरदुग्रविष जलदक्षिपरीक्षरदुग्रविष श्वसनोष्मभरः स महाभुजगः श्वशनोष्मभरः स महाभुजगः श्वशनोष्मभरः स महाभुजगः परिदश्य भवन्तमनन्तबलम् परिदश्य भवन्तमनन्तबलम् परिदश्य भवन्तमनन्तबलम् मवेष्टयदस्फुटचेष्टमहो परिवेष्टयदस्फुटचेष्टमहो परिवेष्टयदस्फुटचेष्टमहो
अस्तु अत्र समवेष्टयदस्फुट इति अस्ति चिन्ता न समवेष्टे पाठभेदः पाठभेदः अविलोक्य भवन्तमथाकुलिते मथाकुलिते अविलोक्य भवन्तमथाकुलिते अविलोक्य भवन्तमथाकुलिते तटगामिनि बालकधेनुगणे तटगामिनि बालकधेनुगणे तटगामिनि बालकधेनुगणे व्रजगेहतलेप्यनिमित्तशतम् व्रजगेहतलेऽप्यनिमित्तशतम् व्रजगेहतलेऽप्यनिमित्तशतम् समुदीक्ष्य गता यमुनां पशुपाः समुदीक्ष्य गता यमुनां पशुपाः समुदीक्ष्य गता यमुनां पशुपाः उत्तमम् अखिलेषु विभो भवदीयदशाम् अखिलेषु विभो भवदीयदशाम् अखिलेषु विभो भवदीयदशाम् अवलोक्य जिहासुषु जीवभरम् अवलोक्य जिहासुषु जीवभरम् अवलोक्य जिहासुषु जीवभरम् अणिबन्धनमाशु विमुच्य जवात् फणिबन्धन माशु विमुच्य जवात् पणिबन्धन माशु विमुच्य जवात् उदगम्यतः सजुषा भवता उदगम्यतः सजुषा भवता उदगम्यतः सजुषा भवता उत्तमम् अधिरुह्य ततः फणिराजफणान् अधिरुह्य ततः फणिराजफणान् अधिरुह्य ततः फणिराजफणान् नृते भवता मृदुपादरुचा ननृते भवता मृदुपादरुचा ननृते भवता मृदुपादरुचा कलशिञ्जित नूपुरमञ्जुमिलत् कलशिञ्जितनूपुरमञ्जुमिलत् कलशिञ्जितनूपुरमञ्जुमिलत् करकङ्कणसङ्कुलसङ्क्वणितम् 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 उत्तमम् जहुषुः पशुपास्तु तुषुर्मुनयः जहृषुः पशुपास्तु तुषुर्मुनयः जहृषुः पशुपास्तु तुषुर्मुनयः ववृषुः कुसुमानि सुरेन्द्रगणाः ववृषुः कुसुमानि सुरेन्द्रगणाः ववृषुः कुसुमानि सुरेन्द्रगणाः त्वयि नृत्यति मारुतगेहपते त्वयि नृत्यति मारुतगेहपते त्वयि नृत्यति मारुतगेहपते परिपाहि समां त्वमदान्तगदात् परिपाहि समां त्वमदान्तगदात् परिपाहि समां त्वमदान्तगदात् इति कालीयमर्दने कालीयशिरसि भगवन्नर्तनवर्णनम् पञ्चपञ्चाशन्दशकम् ॐ तत्सत् हरये नमः हरये नमः हरये नमः कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि ॐ तत्सत् सर्वेभ्यः नमस्कारः धन्यवादाः शुभरात्रि पुनर्मिलामः तावत् शुभमस्तु।
ಧನ್ಯವಾದ.